राम राधे श्याम सिया राम। चलिए अब तुलसी वर्षा करना है। देखो तुलसी वर्षा कैसे करना है बता रहा हूं, ध्यान से देख लो, सुन लो, समझ लो। सबसे पहली बात, तुलसी का एक मंजरी, एक पत्ता भी नीचे नहीं गिरना चाहिए, इसका ख्याल रखना। मैं देखता हूं कि तुलसी पत्ता नीचे गिरा रहता है कई बार, एक तुलसी का पत्ता नीचे नहीं गिरना चाहिए, इसका विशेष ख्याल रखोगे। एक पत्ता भी नीचे गिर गया तो तुमको तुलसी वर्षा का फल नहीं मिलेगा, तो जमीन में नहीं गिरना चाहिए, याद रखना। दूसरी चीज, तुलसी को तोड़ तोड़ के आपको पेपर में डालना है और कहना है ओम श्री कृष्णाय नमः, ओम नमो भगवते वासुदेवाय। ये जाप करना है, आपस में बात नहीं करना है। तुलसी जो तुलसी डालते जाके वो खत्म हो गया, फिर डाले हुए तुलसी को फिर से डालना चालू करना है, ठीक है, बात नहीं करना है। तुलसी वर्षा से हमारे पापों का नाश होता है। तुलसी वर्षा हम करते हैं तो हमको पुण्य प्राप्ति होता है। और तुलसी पत्र को स्वर्ण माना गया है, तो सोने का दान करोगे तो उसके लिए मौन होकर के करना है, बात नहीं करना है। ओम नमो भगवते वासुदेवाय। आधुनिक युग नहीं सुने इसके गाय नहीं था मगर कम से कम ना अनुप जलोटा के 15-20 ठन आवे। चलो क्या चीज है वो तो बैठ जाएगा और गला मेरा। बोलो वृंदावन बिहारी लाल की जय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगवृन्दारगम्यं वन्दे विष्णुं भवभयहरणं सर्वलोकैकनाथं। बोलो वृंदावन बिहारी लाल की जय। चलिए आप लोग प्रारंभ करेंगे। तुलसी जी का पत्र तोड़िएगा, नाखून का यूज नहीं करेंगे, है ना, तुलसी नाखून से नहीं तोड़ा जाता। चलिए प्रारंभ करेंगे, एक पत्र छोड़ते जाइएगा। श्री गणेशाय नमः, श्री वेद पुरुषाय नमः, श्री परमात्मे नमः, श्री गुरु शरण कमलेभ्यो नमो नमः। यस्य स्मरणमात्रेण जन्म संसार वन्दना विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे वैशं नमः। समस्त भूतानां आदिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभु विष्णवे वैशंपायन वाचा कृत्वा धर्माण सेना पावनानि च सर्वसा युधिष्ठिरा शान्तन पावनरेवा विवासदा युधिष्ठिर वाचा किमेकं दैवतं लोके किं वावेकं परायणं सुवन्दागमर्थिदा प्रयुर्मानवासं बोधरमाधर्मधर्माणं धर्मादिक्तमोदा किं च वन्मुच्यते दर्शनदुर्जन्मसंसारवन्दना विष्णुवाचा जगन्मूर्देव देवं अनन्तं पुरुषोत्तमं सुवर्णामस्त्रेण पुरुषाच नित्यं भक्त्या पुरुषमव्यं ध्यायेत्वशिक्षायमानश्रमियुजा अनादरं विष्णु सर्वलोकमहेश्वरा लोकादक्ष सुवर्णनित्यं सर्वदुःखादिगं ब्रह्मण्यं सर्वधर्मं लोकानां कृतवृतं लोकनाथम् अद्भुतं सर्वभूतवद्वं एतमेतरवधर्माणं धर्मोदिक्तं वदायत्या पुण्डरीकास्तवे चेन्नरसदा परं व्योम तेजा परं व्योमात्मा परं व्योमात्मा परं व्यापरायणं पवित्रमणानं पवित्रं व्योमङ्गलानं च मङ्गलां देवतं देवतानां च भूतानां च यो पितायता सर्वाणि भूतानि नित्यादि युगागमि यस्मिश्च प्रतिम्यान्ते पुनरेवायुवाच्छे तस्य लोकप्रधान। प्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रं मे शृणु बाबुवायाभ्यः यानि नामानि गौणानि ख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतमे। ॐ विश्वं विष्णु सत्कारो भूतभव्याभूतकृद्भूतभूतभावन भूतात्मा भूतभावना भूतात्मा परमात्मा चान्तानं परमागते अव्यापुरुषाक्षी क्षेत्रज्ञचरैव च योगो योगविधानेन प्रधानपुरुषेश्वरा नारसिंहं कोशिमान् केशव पुरुषोत्तमः सर्वा सर्वा शिवस्थान भूताद्रव्य संभवर्भावनोर्भर्ता प्रभुवापुरीश्वरा स्वयंभू संभुरात्मा पुष्पराक्षमास्वना अनादिनदिनं दादा दादा दादोत्तमा प्रियो मे ऋषिकेशवतनामरप्रभो विश्वकर्मा मनुष्यस्वाद्रुवा आग्रह साक्षा कृष्णो लोहिता चतुर्नाम प्रबुद्धेकगुद्धाम पुत्रं मंगलपुरम ईशान प्राणदा प्राण ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भोगर्भो माधवर मधुसूदना ईश्वरो विक्रमी तन्वी मेधावी विक्रम क्रम उत्तरोदरादरात्मा सुरेशा शरणं शरमाश्वरेद प्रजाभा अशमसर्वव्यालाला आत्मा सर्वयोगी वज्रवज्रगुणा सत्या समात्मा संपिता समा अमोघ पुंडरीकाक्ष विश्वकर्मा जगन्ति प्रभु शिरा प्रभु स्थानो वरारो महद्बाबा सर्वगा सर्वविद्वान् सर्वक्षोजनार्दना वेदो वेद विदव्यंगो वेदांगो वेद वेद कवि लोकाध्यक्ष कादक्ष धर्माध्यक्ष कृतकृता चतुरात्मा चतुर्व्यूह चतुर्दृष्टा चतुर्भुजा प्राजिष्णु भोजन मुक्ता सजिष्णु जगदादिजा अनुगो विजयोजिता विश्वयोनि पुनर्वसोपेन्द्र वामना प्रांसोनुवाभुषिता दत्त संग्रह तन्त्रो धृतात्मनिमो यम वैद्य वैद्यता योगी वीरहो माधवो मधु अतीन्द्रियो महायोगी महाशो महाबलः महाबुद्धिर् महावीर्यो महाशक्ति महादुदेय निर्देशमुखो श्रीमान् मे आत्मा जीवहिवासो वैवर्तसंगदेय गोविंद गोविंद मरीशीलमदवंसदा सुवर्णो अंशगोत्तम हिरण्यानावासुदबाबनाव प्रजापति अमृता सदा सदा संधाता संजाता जो ध्रुवराजदा विदत्ता दृष्टादिया गुरु गुरु तमो दाम दाम दत्ता पराक्रमानि वसो निमसाद बाजी बाजी गुरुराज व्याग्रमी गामिनी शिमान श्री नायुनि धन समीरणा सहस्र मूर्ता विश्वात्मा सहस्र राज सहस्र पादावर्त प्रवृत्तात्मा सर्वदा सर्वदा सर्वद्रावण्येन लोधरण धरा सुप्रसादं शन्नात्मा विश्व तत्कर्ता चक्ता साध्यो चिन्नो नारायण संख्यो प्रमेयात्मा विशिष्टा कृत्या च्युति यथार्थ संकल्पात्मा साधना शाभ्यो विष्णु मृग परमा विशोधरः वर्तनो वर्तमानश्च चित्ता सुजातः सत्यधर्म पराक्रमः भूतभव्यनादा भुवनामामनोल्लाकामः कामकान्दा काम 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 भो युगादिकुलामृतो नैकमायुमासना अर्धस्योर्यादारूपश्च ज्ञानचिता इष्टं शिष्टकेण्डानिगण्डेन उचोर्ष क्रोधः क्रोधकर्ता वाहु विधिधराच्युता प्राज्ञा प्राण प्राणद्रो वायुवायना कारण कारण कर्ता विकर्ता रामो विरामो विरजो मार्मणीयो नयोनः वीरः शक्तिमा सृष्टो धर्मो विदोत्तमा वैकुण्ठ पुरुषा प्राण प्राणदः प्राणदा प्रदो हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुर्योच्युतः हरितो सुदर्शनागाला परमेश परिग्रह उर्गवो संवत्सरो दक्षो विश्रामो सुदक्षिणा विस्तारास्थानो बीज प्रमाण बीजव्यम मृतो नर्तो महागोम महाभोग महाधना गर्भस्त्रीस्तन्यसिंहदातन्यस्तदा उत्तरोपगुप्ता ज्ञानज्ञान पुरातन शरीरभूतभूतात्मा मित्रो भूरि दक्षिणा सोमो सोमामृतमां योगिज्ञाचिता। महावरो गोविंद सुवर्ण योगविरोगहरो गुप्तचक्रगदाधरा वेदो स्वांगुलितं कृष्णो रणसंकर्षणो च्युतः वरुणो वृक्षाभिद्वाराग्रहात्मना भगवान् भगवानन्दे वनमाली हरायुधादित्योरुज्योतिरादित्या श्रीकृष्णो जगदादित्या सुगन्धादित्यात्मा दारुणो अग्निवर्तोन्वर्तात्मा। ब्रह्मण ब्रह्मणे ब्रह्मे ब्रह्म ब्रह्मण प्रिया ब्रह्म कर्म महाकर्म महातेज महार्ग महाकृतो महामाग्य गो महाजे महाहबी सत्य स्वादे सर्वज्ञा स्वादे सोदरम रत्न प्रिया पूर्ण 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 सदा मनोजा दाता सुरे दाता प्रताप देवा वसुदेवो दुर्जन महा सकता सर्वदानु सर्व परायण सुरसेनो जन राज शिवान संसायते भूतवास वासुदेवा दर्भः दर्भलो ईश्वरा योग प्रजान शिव। आत्मयोनि स्वयं जातो व्याख्याय गदेवती नंदना स्पष्टा इति पापानासन संगवि संगे संगतन्वागदाधरा रथंगगाणि रक्षोभ्यं सर्वप्रहरणाय सर्वप्रहरणो नमः इति ईशं महात्मनां नाम सहस्रं दिव्यानामशेषां त्रिपुटिना इदं शृणुयात्। या सर्वदा प्रधानं योगिनी सुवन्देन निरात्मत्यं भक्ति योगिनी वासुदेव परायणः। सर्वभावाविशुद्धात्मा याति हर्म सनातन वासुदेव भक्तानां विद्यते जन्म मृत्यु जरा रोग व्याधि वसुदेवस्य विजयेन महात्मना ततो गन्धर्वो यभोजनक्षणाशक्तिश्वरकृष्णराजराइन्द्राणि बुद्धि तत्त्वा तेज महाबला वसुदेव कुमट्पाण्डो अचाराधर्मो धर्मस्यात्मनर्षियोत्तरो देवा महाभूतानि धातवः जिज्ञावाचेदं यन्नो नारायण वा ज्ञानयोगे योगयोगेन तत्ताज्ञ कर्म च वेदसहस्राणि गर्भाज्ञ एको न विष्णु लोकाचार्यभूतं भगवतो विष्णु व्यासेन कीर्तन अपने श्रियं वाप्य सुखानि च विश्वेश्वरं नित्यं देवं जगतं प्रभाव्यं भजन्ति हे भूतोर्भ्यक्तं यान्ति वेद परामा। ॐ तत्सदिति श्रीमद्भगवते सत्सहस्रनाम संहिताय विष्णुनाम विष्णु दिव्य सहस्रनाम स्तोत्रम्। ॐ हरि तत्सत् ॐ हरि तत्सत् ॐ हरि तत्सत् ॐ हरि तत्सत्। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय नमः। बोल वृंदावन बिहारी लाल की, भागवत भगवान की, श्री राधा रानी सरकार की, पूज्य गुरुदेव भगवान की, पूज्य व्यास जी महाराज की। आइए, जितने माता जन तुलसी बांटे हुए थे वो पात्र ले लेंगे। एक पात्र में घूम घूम के आप सभी तुलसी को लाइएगा और पात्र में लाते समय पैर में नहीं लगनी चाहिए, लाकर भगवान के चरणों में समर्पित कर देंगे। और मैं परीक्षित जी से निवेदन करूं कि ऊपर आएंगे और भगवान के चरणों पर, भगवान भागवत भगवान के ऊपर आप तुलसी समर्पित कर देंगे, स्वर्ण रूपी तुलसी को। और बाकी लोगों का जो है सोना दीदी देख।